प्रचोदया एकदंतं
चतुर्हस्तं पाशमाङ्कुशधारिणाम् अभयं वरदं हस्तैर्विप्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पादनकं रक्तवाससाम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजिताम् भक्तानुकम्पिनं देवं जगत्कारणमच्युताम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः ॐ नमो व्रातपतये नमो गणपतये नमः पमथपतये नमस्ते सुलम्बोदरायैकविघ्नविनाशिने शिवसुताय वरीवरदमूर्तये नमो नमः इदमथर्वशीर्षो यो दीपे स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्बाधते स सर्वतः सुखमेधते स पञ्चमहापातको पातप्रमुच्यते सायमधीयानो दिवस्कृतं पापमनाशयति प्रातरधीयानो रात्रिकृतं पापमनाशयति सायं प्रातः प्रमुच्यानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशिष्यमशिष्याय न देयम् यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यमकामधीते तन्तनमने साधयेत अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थाः मनश्चपति स विद्यावान् भवति विद्याधर्वणवाक्यम् ब्रह्माद्याचरणं विद्यात् न विवेति कदाचनेति यो दुर्वां गुरैर्यजति स वैष्णवोपभवति यो नार्यजति स यशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यमभिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणा सामय गृहीत्वा सूर्यवरजस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्ना प्रमुच्यते महापापा प्रमुच्यते महादोषा प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम क्षभिर्जयत्राः हिरैरङ्गैस्तिष्ठ्वा पुंसस्तनौ विरहसे मयि देवहितञ्जदा महागणपतिर्देवतायै नमः ॐ श्री सिद्धि विनायक